नमः सर्वेभ्यः बंधुओं। तथास्तु संस्कृत अकादमी हरियाणा आप सभी का हार्दिक अभिनंदन करती है। आज हम केवीएस एनवीएस टीयर 2 के पाठ्यक्रम के अंतर्गत रघुवंश का जो विषय निर्धारित है उसे लेकर उपस्थित हुए हैं। इसमें रघुवंश का प्रथम सर्ग और प्रथम सर्ग से भी केवल प्रथम 25 जो श्लोक हैं वही पाठ्यक्रम में रखे गए हैं। तो चलिए हम प्रारंभ करते हैं। सर्वप्रथम रघुवंश के विषय में हमें ये जानना चाहिए कि रघुवंश यह संस्कृत साहित्य का किस विधा का ग्रंथ है। तो संस्कृत साहित्य में अनेकों प्रकार की विधाएं परिपूर्ण रूप से प्राप्त होती हैं, जैसे नाटक हुआ, जैसे काव्य हुआ, जैसे महाकाव्य, खंड काव्य, प्रकरण, रूपक इत्यादि हैं। इन सभी विधाओं में रघुवंश की विधा कौन सी है? तो रघुवंश की विधा है महाकाव्यम। महाकाव्यम विधा का यह ग्रंथ है। और महाकाव्य किसे कहा जाता है? वो सब अलंकार शास्त्र के जो ग्रंथ हैं, सर्गबंधो महाकाव्यम, तत्रैको नायकस्वरः इत्यादि, तत्त प्रसंग में हम इन विषयों को देख चुके हैं। तो रघुवंश महाकाव्य का प्रथम सर्ग का प्रथम श्लोक अब हम प्रारंभ करते हैं। चलिए। वागर्थाविव संपृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। वागर्थाविव संपृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। सर्वप्रथमं वयम् एतस्य श्लोकस्य अर्थकरणे पदानां पृथक् पृथक् विभाजनं कृत्वा पश्यामः। कथं? सर्वप्रथममस्ति वागर्थौ। सर्वप्रथमः शब्दः वर्तते वागर्थौ। वागर्थौ तदा अस्ति इव, पुनः संपृक्तौ। संपृक्तौ तदनन्तरं वागर्थ प्रतिपत्तये। वागर्थ प्रतिपत्तये इति। तदनन्तरं वर्तते जगतः, पुनः पितरौ। पितरौ पुनः वन्दे, अनन्तरं पार्वती परमेश्वरौ इति वर्तते। एवं प्रकारेण अत्र वागर्थौ इव संपृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति पृथक्शः वयं शब्दानाम् एतद् विभाजनं दृष्टवन्तः। वागर्थौ इत्युक्ते वाक् च अर्थश्च इति यदा द्वन्द्व समासः क्रियते तस्य तदा भवति वागर्थौ इति। एकं पदं वागर्थौ इत्युक्ते वाणी, पुनः वाण्याः अर्थः, वाणी तस्य अर्थश्च इति अभवत् वागर्थौ। इव इत्युक्ते इव एतद् एकम् अव्ययपदमस्ति। इव इत्युक्ते तुल्यं। तुल्यता प्रदर्शनार्थं वयम् इव इति पदस्य उपयोगं कुर्मः। तर्हि वागर्थौ इव, वाणी पुनः अर्थः इति उभयं यदस्ति तेन तुल्यं
तत्समानम् इत्युक्ते किं तत्समानं? संपृक्तौ परस्परं सम्बद्धौ वाणी अर्थेन सम्बद्धा अर्थश्च वाण्या सम्बद्धः इति यद् भावः वर्तते तदस्ति वाण्याः अर्थस्य च सम्पृक्तिः, परस्परं सम्पर्कः, परस्परं सम्बद्धता। वागर्थौ इव सम्पृक्तौ यथा वाणी अर्थश्च परस्परं सम्पृक्तौ स्तः तद्वद् एव जगतः पितरौ पार्वती परमेश्वरौ अपि। पार्वती च परमेश्वरः च इत्युक्ते भगवती पार्वती पुनः भगवान् शिवः, एतौ अपि वागर्थौ इव परस्परं सम्पृक्तौ स्तः। पुनः एतयोः विशेषणमत्र दत्तमस्ति जगतः पितरौ। एतौ द्वौ अपि जगतः पितरौ स्तः। पितरौ इत्युक्ते माता च पिता च इति पितरौ। तर्हि पार्वती माता जगतः अस्ति, पुनः जगतः पिता अस्ति परमेश्वरः। तर्हि जगतः इत्युक्ते विश्वस्य, संसारस्य, संसारस्य माता पुनश्च संसारस्य पिता कौ स्तः? पार्वती परमेश्वरौ। कीदृशौ पार्वती परमेश्वरौ स्तः? वागर्थौ इव सम्पृक्तौ यथा वाणी अर्थश्च तयोः सम्पृक्तिर्भवति, सम्बद्धता भवति परस्परं, तद्वदेव तत्तुल्यमेव एतौ जगतः पितरौ पार्वती परमेश्वरौ स्तः इति एकम् अर्थम् अभवत्, एकः भावः अभवत्, एकः अर्थः। तर्हि वागर्थप्रतिपत्तये इत्युक्ते वाण्याः अर्थस्य च प्रतिपत्तिः ज्ञानं सम्यक् प्रकारेण तस्य ज्ञानम् अस्माकं भवेत्। वाण्याः ज्ञानं भवेत्, अर्थस्य ज्ञानं भवेत्। यद्वयं सम्पूर्णजीवने वाण्याः उपयोगं कुर्मः तद्विषये रहस्यानाम् उद्घाटनं, पुनः यदि कश्चन वाणी वदति तस्य अर्थः अस्माभिः कथं करणीयः तस्यापि सर्वं रहस्योद्घाटनम् अस्माकं पुरतः भवेदिति इति विचिन्त्य, इति मनसि निधाय, इति मनसि संस्थाप्य वयं वन्दे इत्युक्ते अहं वन्दे। अत्र अहं वन्दे इति भावः एव अस्ति। वयम् इत्युक्ते यतोहि वयं सर्वेपि तथास्तु संस्कृत अकादम्याः ये विद्यार्थिनः, शिक्षकाः, बान्धवाः सन्ति तद्दृष्ट्या मया उक्तमस्ति वयं वन्दामहे इति। किन्तु अत्र महाकविः कालिदासः वदति अहं वन्दे इत्युक्ते अहं वन्दनं करोमि, अहं नमस्कारं करोमि इति भावः। तर्हि एतस्य श्लोकस्य प्रथमस्य मङ्गलाचरणस्वरूपस्य अर्थः एवम् अभवत्, अहं वागर्थप्रतिपत्तये इत्युक्ते वाण्याः अर्थस्य च सम्यक् ज्ञानं भवेत् इति मनसि निधाय, इति विचिन्त्य तस्य सम्यक् ज्ञानार्थं वागर्थौ इव सम्पृक्तौ वाण्याः पुनः अर्थस्य च तुल्यं ययोः सम्पृक्तिर्भवति कौ तौ जगतः पितरौ पार्वती परमेश्वरौ तौ वन्दे इत्युक्ते तयोः अहं वन्दनं करोमि इति भावः वर्तते। वाणी और अर्थ के समान जो परस्पर संबद्ध हैं उन जगत के माता पिता पार्वती परमेश्वर को मैं वाणी और अर्थ के सम्यक ज्ञान के लिए नमस्कार करता हूँ, मैं उनकी वंदना करता हूँ। यह इस श्लोक का भाव है। अस्तु, इदानीं वयं दृष्टवन्तः प्रथमश्लोकस्य मङ्गलाचरणस्वरूपस्य अर्थं वयं दृष्टवन्तः। पुनः अग्रिमं श्लोकं स्वीकृत्य पुनरागमिष्यामः। तावत् जयतु संस्कृतं, जयतु भारतम्। ओम्।